शन्तमया गिरिशन्ताभिचाकशीः जामिकुङ्गिरिशन्तहस्ते बिभर्गस्तवे शिवाङ्गिरतान् कुरु माहिग्गुंसीः कुरुकं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मग्नो सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अयोश्च सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुवः असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जेषैनग्मुर्द्रा अभितो दिक्षु श्रिताः सहस्रशो वैहागुहेड ईमहे असौजो सर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदिशन्नदिशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य स्तवानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्वमुभयोराज्ञोर्जाम्ब याश्चते हस्तैथवः पराता भगवो बप दियन्धनुः कपर्दिनो विशल्यो बाणवाभूत अनेशन्नस्य जातिकव आभुरस्यानिकं गधिः जाते हेतिं मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अतो जयिभुस्तवारे अस्मन्निधे हितम् अवद्यधनुष्वग्नो सहस्राक्षसते बुधे निषेधशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय कृष्णवे उभाभ्यामुदते नमो बाहुर्यान्तवदन्वरे मानो महान्तमुदमानो अर्भकं मान उक्षन्तमुदमान उक्षितं मानो बधिः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो चेतनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिखः मानो वीरान् रुद्रभामिनो बधिरेह विकमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः षड्भिञ्जराय द्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततारिणे क्षेत्राणां पतये
वृक्षाणां पतये नमो नमो भुवन्तये पारिवस्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते वत्तीनां पतये नमो नमः कृष्णाय तया धावते सर्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो दीघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विघ्निन्तानां पतये नमः नमः उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायश्चवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयच्छद्भ्यो सद्भ्यश्चवो नमो नमो विश्रीदद्भ्यो विद्यद्भ्यश्चवो नमो नमः स्वपद्भ्यो जागृद्भ्यश्चवो नमो नमः शयानेभ्य आसीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमो श्वेभ्यो श्वपतिभ्यश्चवो नमो नमः आभ्यादिनेभ्यो विविध्यन्तेभ्यश्चवो नमो नमः उगणाभ्यस्त्रिगुहादिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथिभ्यो अरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निगादेभ्यः पुञ्जिष्ठेभ्यश्चवो नमो नमः स्वरिभ्यो मृगयुभ्यश्चवो नमो नमः शुभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो नीरुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिगीयसे च नमो
वीराय च नमः शीघ्राय च शीघ्राय च नमः कूर्म्याय च वसुवन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः पूर्वर्जाय च कल्याय च नमो अन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुकेणाय च शूरथाय च नमः शूराय च ववेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरुदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो कृष्णवे च प्रमिषाय च नमो निखङ्गिने चेकुदिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वीध्याय च कपियाय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वाद्याय च रेम्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शव्याय च फेन्याय च नमः सीकत्याय च प्रवास्याय च नमः किङ्कुशिलाय च क्षयणाय च नमः कपर्दिने च कुलस्थये च नमः हिरण्याय च प्रपद्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेष्याय च नमो हृदयाय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हृदयाय च नमः पागुसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आकीदते च प्रकीदते च नमः इकुकृभ्यो धनुकृभ्यश्च वो नमो नमो वः गिरिकेभ्यो देवानागुंहृदयेभ्यो
मत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिरेहतेभ्यः रापे अन्दाससपाते दारिद्रानीललोहिता आसां प्रजानामेकां पशूनां भेर्मारोग्मोचनः किञ्चनाममता इमारुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन् जनातुरम्भ जाते रुद्रशिवा तनुः शिवा विश्वाः भेकरी शिवा रुद्रस्य भेकरी तयानो मृडजीवसे परिलो रुद्रस्य हे त्रिवेणक्तु पालितुवे अस्य दुम्मतिरघायोः अवस्थिरा मघवद्वस्तानुपवामि वस्तोकायतनयाय मृड मीषम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं विभ्रदागहि विकीर्द्रविलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रग्मुहेतयोर्न्यमसमन्निवपन्पुताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि देर्द्रा अधिभूम्याम् एकाकुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि एकाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवग्मुर्द्रा उपश्रिताः एकाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः एकाकुसहस्रयोजने वधन्वानि तन्मसि ये वृक्षे भूषकपिञ्जरानि नीलग्रीवा विलोहिताः एकाकुसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः एकाकुसहस्रयोजने वधन्वानि तन्मसि ये पथां पथि रक्षय ऐलवृता आयुर्जुधाः एकाकुसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि कङ्गिणः एकाकुसहस्रयोजने वधन्वानि तन्मसि येऽन्ये कुपि विद्यन्ति पात्रे कुपिवतो जनान्न एकाकुसहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयाद्गुंसश्च दिशो रुद्रावितस्थिरे एकाकुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि देहाम्बरे कमिघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तुकमोजश्च नो द्वेष्टितमेकाञ्जं भेदतमः नमो
चीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिकमोजश्चरो द्वेषितमेकाञ्जं भेदतमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जे कामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते